जलदां पदीं कुरु विभो भूमिं समाश्वासिताम् रक्ष्याम्यर्जुन सारथिं यदुपदे तुभ्यं नमोऽस्ति त्वयं या दत्तश्चिददासुरो यशो व्योमो हतशौरिणा अक्रूरकं सवाक्यादे उषसि तदतयेन भाग्यं सञ्चिन्त्य कृष्ण स्मृतिकरणतः नन्दकेः प्रदोषे दृष्ट्वा रामं च कृष्णं प्रमुदितहृदय तत्परान्ते प्रणम्य स्वाभ्यामालिङ्गितः सन् वरसैः सादरं मानितो भूते त्यक्त्वा नो याति कृष्णः प्रतिमधुरमणि आकुला गोपनार्यो गायन्त्य कृष्णनाम प्रियविरहसुजा सहस्रमुच्चैर्विरेभुः अक्रूरो बालकाभ्यासित रथमनयते सूरजायां स भक्तो मज्जन् पश्यन्ननन्दं तदुपरिमस्तौते भूमन्नौमि भगवन्तमादिपुरुषं कन्नाभिपद्मोदितो ब्रह्मालोकपितामहो विभवतो रूपं न जानात्यहो नानारूपधरोऽर्पितं सकलमपि आदाय कारुण्यतो भक्तानां चलितं ददासि खलु मां प्राणप्रपन्नं प्रभो कृष्णो अमृतेन नीतो मधुपुरमहिलैः पूजितः संस्तुतः सन् पृष्ठं चादत्तवस्त्रं रजकमुन्मतं वृक्षवासं निहत्य वस्त्राण्यादाय भक्ते प्रकटितकरुणो वायगे वासगेहं हत्वा दुष्टसुधाम्नो